ईश्वराय नमः। अतस्तव चिन्तामणि षड्विंशः श्लोकः। मग्नैर्भीमे भवाम्बोध निलये दुःखयादसां भक्तिचिन्तामणिं शार्वं ततः प्राप्य न किञ्चितं। मग्नैर्भीमे भवाम्बोध निलये दुःखयादसां भक्तिचिन्तामणिं शार्वं ततः प्राप्य न किञ्चितम्। अन्वयः। दुःखयादसां निलये भीमे भवाम्बोध मग्नैः जनैः ततः शार्वं भक्तिचिन्तामणिं प्राप्य किं न जितम्। समासः व्याकरणञ्च। भवाम्बोध भवः नाम संसारः एव अम्भोधिः नाम समुद्रः इति भवाम्भोधिः रूपककर्मधारयः समासः। तस्मिन् भवाम्बोध दुःखयादसां दुःखानि एव यादांसि जलजन्तवः इति दुःखयादांसि रूपककर्मधारयः। तेषां दुःखयादसां यादस् सकारान्त नपुंसकलिङ्गः शब्दः अस्ति। अस्य अर्थः जलजन्तुः वा मकरादिः भवति। भक्तिचिन्तामणिः भक्तिः एव चिन्तामणिः इति भक्तिचिन्तामणिः तं भक्तिचिन्तामणिं शार्वं शर्वस्य भावः शर्वस्य अयम् इति शार्वः अण् प्रत्ययः तं शार्वम् इति भक्तिचिन्तामणिम् इत्यस्य विशेषणम् अस्ति। पदार्थः टीकारहस्यञ्च। अस्मिन् श्लोके भयप्रदसंसारस्य तथा च तस्मिन् एव भयङ्करस्थाने शिवभक्तेः अमूल्यरत्नस्य प्राप्तिः वर्ण्यते। मग्नैः जनैः क्षेमराजः वदति निरवशेषं ब्रूडितैः ये संसारे पूर्णतया निमग्नाः वा ब्रूडिताः सन्ति। भीमे भवाम्बोध दुरुत्तरक्लेशमयि संसाराब्ध तस्मिन् संसारसागरे य अतीव भीमः अर्थात् भयङ्करः अस्ति यं तरितुं सर्वथा अशक्यम् अस्ति। निलये दुःखयादसां यः समुद्रः कीदृशः अस्ति सः समुद्रः कीदृशः अस्ति सः दुःखरूपमकरादीनां निवासस्थानं निलयः अस्ति। निवासस्थानं नाम निलयः। क्षेमराजः अत्र दुःखस्य त्रिविधं रूपं निर्दर्शति। उपतापाः एव यादांसि। आदिभौतिक आधिदैविक आध्यात्मिक तापाः एव तस्मिन् समुद्रे स्थिताः भयङ्करजलजन्तवः सन्ति। ततः प्राप्य तत एव तन्मध्यादेव तस्मात् अगाधसमुद्रात् एव तस्य मध्यात् एव प्राप्येति अर्थः। शार्वं भक्तिचिन्तामणिं शर्वस्य विश्वस्य शरणदातुः शिवस्य सम्बन्धिनं भक्तिरूपी चिन्तामणिं प्राप्य। चिन्तामणिः तादृशं कल्पितं रत्नमस्ति यत् सर्वान् चिन्तितमनोरथान् पूरयति। प्राप्यत्यस्य रहस्यम्। अत्र क्षेमराजः वदति तदिच्छया एव लब्ध्वा अकस्मादेव प्राप्य। संसारे मग्नः जनः स्वप्रयासेन तत् रत्नं न प्राप्नोति अपितु शिवस्य एव अनुग्रहेण अकस्मात् शक्तिपातात् तत् प्राप्नोति। न किञ्जातं तेन जनेन तत्किं वस्तु अस्ति यत् न जितं। किन्न जितं तेन जनेन तत्किं वस्तु अस्ति यत् न जितं। जितमित्यस्य अर्थद्वयं। न अभिभूतं न नष्टं। तत्किं क्लेशादि अस्ति यत् न नष्टं जातम् अर्थात् तस्य सर्वे तापाः नष्टाः। न प्राप्तं लब्धं सः कः भोगः वा अपवर्गः मोक्षः अस्ति यः न प्राप्तः अर्थात् सर्वम् अभीष्टं झटिति शीघ्रमेव लब्धं तेन। आगमप्रमाणं। क्षेमराजः श्लोकस्य अन्ते आगमानां प्रमाणं ददाति यत् नन्दीमहाकालादीनां शिवगणानाम् अभीष्टप्राप्तिः अपि एवमेव शिवभक्तिचिन्तामणेः प्रभावात् एव जाता आसीत्। ते अपि पूर्वं संसारसागरे एव आसन् परन्तु शिवभक्तिं प्राप्य ते सर्वेश्वरतुल्याः सञ्जाताः। मुख्यं तात्पर्यम्। अयं संसारः कश्चन भयङ्करः समुद्रः अस्ति। अस्मिन् आधिभौतिकादीनि दुःखानि एव मकरादि जलजन्तवः सन्ति ये जनान् खादन्ति। ये जनाः एतस्मिन् भयङ्करे दुःखरूपजलजन्तुपूर्णे संसारसमुद्रे पूर्णतया निमग्नाः ब्रूडिताः सन्ति ते अपि जनाः यदि शिवस्य अनुग्रहेण तस्य संसारसमुद्रस्य मध्यात् एव शिवभक्तिरूपी चिन्तामणिं प्राप्नुवन्ति तर्हि तैः जनैः एतस्मिन् जगति किं न जितम्।
अर्थात् तत् रत्नं प्राप्य तेषां सर्वे संसारिक्लेशाः तत्क्षणमेव जिताः नष्टाः भवन्ति। तथा च भोगापवर्गरूपाः सर्वे पुरुषार्थाः अपि जिताः प्राप्ताः एव भवन्ति। अतः स्तोत्रकारेण स्वस्य अस्य स्तोत्रस्य नाम अपि स्तवचिन्तामणिः इति अतीव सार्थकतया स्थापितम् अस्ति, यतो हि अयं स्तवः अपि चिन्तामणिरत्नमिव सर्वफलदायकः अस्ति। मग्नैर्भीमे भवाम्बोधौ निलये दुःखयादसां भक्तिचिन्तामणिं शार्वं ततः प्राप्य न किञ्चितम् इति शिवम्।